गणेशपुराणं क्रीडाखण्ड 61तमोऽध्यायः। दैत्यदमनं विराटरूपदर्शनञ्च। विनायक उवाच निदृशो दृष्टपूर्वो मे बली च वीर्यवत्तरः। इदानीं पौरुषं पश्य मम बालस्य चेष्टितम्। इत्युक्त्वा पुनरेवासौ बाणं तूणादकर्षयत्। आकर्णं धनुराकृष्य प्राक्षिपत्तं नरान्तकम्। प्रकाशयन् व्योमतलं पातयन् वृक्षसञ्चयम्। आन्दोलयन्निवययो पुष्पवत्तं नरान्तकम्। स बाणोच्छेदयत्तस्य चरणौ स पपातः। अर्धकाये निपतिते दैत्ये गर्जद्विनायकः। चरणौ व्योममार्गेण भ्रमन्तौ पतितौ गृहे। देवान्तकस्य महते चूर्णयन्तौ बहून् जनान्। अर्धकायस दैत्येन्द्रो मुखं कृत्वा भयानकम्। अभ्यधावद्बलेनासौ ग्रसन्निव जगत्त्रयम्। तथैव चरणावस्य मायया सम्बभूवतुः। विनायकस्य निकटे बभाषे भ्येत्य दैत्यराट्। त्वया यद्दर्शितं मह्यं पौरुषं कायभेदनात्। चेत्सेत्तवापि चाङ्गानि पश्य मे पौरुषं तथा। श्रुत्वा वाक्यं पुनस्तस्य जगर्जासो विनायकः। शरवृष्टिं पुनरौद्रम् असृजत् दैत्यपुङ्गवे। सोऽपि तां भक्षयामास संख्यातीतमहाबलः। तत एकं महाबाणम् अभिमन्त्र्य विनायकः। अग्नितुण्डं रुक्मपुङ्खं गर्जमाणं भयानकम्। आकर्णं ज्यामपाकृष्य तत्याज दैत्यमस्तके। स ययौ वायुवेगेन तारयन्निव पर्वता। संहरन् पक्षिसङ्घातान् पातयन् वृक्षसञ्चयान्। श्रुत्वा तदीयनिनदं ययुसेनाधीशो दश। पपात दैत्यकण्ठे स गिरिसानो यथा पविः। तदाघाता चिरोप्यस्य पक्षीव गगनं यया। न्यपतत्पैकूजत् पितुर्गे भयानकम्। पुनरन्यच्चिरोऽस्याभूदच्छिन्नमिव पूर्वतत्। ततः कोपेन दैत्यो कीचक्रेक्ष्वेडितमुच्चकैः। बिभ्युसुरा पक्षिसङ्घा सर्वे च जनसञ्चयाः। धरावृष्टिं पुनरौद्रां चक्रे तस्मिन् विनायके। स सर्वां बाणवृष्ट्यैव मध्ये चिच्छेदलघवात्। अहोरात्रमभूद्युद्धं।                                                                                                         गिरिबाणमयं नवम्।
परिशश्रामदेवोऽपि सोऽपि दैत्यो महाबलः चिन्तमवापमहतीं प्रजज्वाल च तेजसा ततो जग्राह परशुं ज्वालामालासमाकुलम् तोलयामास बलवान् च कम्पे धरणी तदा विमानगासुराः सर्वे युद्धं द्रष्टुम् उपगताः च कम्पिरे तदा शेषो बिभाय च रसतले अवासृजत् दैत्यपतो सत्तस्याशु शिरोहरत् पुनरन्यदभूच्चारो शिरो मुकुटकुण्डलम् पुनस्तत्पातयामास शिरक्रुद्धो विनायकः पुनरन्यदभूतस्य छिन्नेत्तस्मिन् पुनः पुनः एवं शतसहस्राणि शिरांसि सोच्चेन्नद्विभुः पुनश्च चिन्तयामास मृतौ दैत्यस्य कारणम् मोहयामास सहसा मायया तं नरान्तकम् शिवस्य वरदानेन गर्वितं बलवत्तरम् नाज्ञासी च तदा दैत्यो परं चात्मानमेव च क्षणाच्च भासते रात्रिः क्षणाच्च दिनमेव च क्षणाच्च भासते स्वर्गं पृथ्वी पातालमेव च जागरश्च सुषुप्तिश्च तुरीया स्वप्न एव च विनायकोऽपि देवो वा नारी वा पुरुषोऽपि वा गुह्यको वात्तसिद्धो वा यक्षो राक्षस एव च गुह्यको वाथ सिद्धो वा यक्षो राक्षस एव च स्वकीयो वा परो वापि पिता वा जननी तु वा निर्जीवो वा सजीवो वा भ्रमादेव मन्यत चिन्तां च परमामाप तर्कयामास चेतसि एवं मे तो वरा दत्ता शिवेन शूलधारिणा अयं च समयप्राप्तः प्रायो मृत्युर्भविष्यति कवच एवं यावच्चिन्तयते पुरस्तावददर्शसः विनायकं विराड्रूपं गगनोर्ध्वगमस्तकं पातालव्याप्तचरणं दिक्श्रोत्रं वृक्षरोमकम् भ्रमद्ब्रह्माण्डरोमाञ्च पयोङ्ग्रीश्रमबिन्दुकम् नखाग्रे यस्य देवानां भान्ति 30 उदरे भान्त्येकदशे भुवनानि 14 ततो विनायको दैत्यं मर्दयामास तत्क्षणात् पादाङ्गुष्ठनखाग्रेण मत्कुणं बालको यथा ततो देवाश्च मुनयो जयशब्दै मुहुर्मुहुः तुष्टुवर्मुमुचु पुष्पवृष्टिं भक्त्या प्रहर्षिताः अन्तर्हिते तु वैराटे रूपे गाद्धरणी विभुम् न
कृत्वा प्रोवाच देवेशम् अर्धभारो हृतो मम पूर्णे हृते पराप्रीतिर्मे स्यात् तस्मात् सदा कुरु तस्यामन्तर्हितायां तु काशीराज पुपूजतम् उवाच च प्रसन्नात्मा विनयवनतो नृपः अत्याश्चर्यं विभो दृष्टं मनोवाण्योरगोचरम् अवतीर्णोऽसि भूभारं हर्तुं तच्च कृतं त्वया 330 कोटिदेवैरवध्योऽयं हतो यतः अतिपुण्येन द्रष्टुं ते विराड्रूपं सुरेश्वर कवच एवं ब्रुवते राजेन्द्र पौरा सर्वे ब्रुवंस्तदा धन्योऽसि बालभावेन सर्वाण्णो भ्रामायस्यहो यश प्रथयितुं सर्वं कृतमेतद्विभो त्वया पुपूजश्च महाभक्त्या प्रार्थयन् नित्यं विभुम् भक्तिं ते ध्येयिणो देव स्ववियोगं च मा कुरु ततो राजा च ते लोका ददुर्दानान्यनेकशः ब्राह्मणान् प्रार्थयामासुरेवमेव जयोस्तु नः उपायनानि च तदा ददुराज्ञे परस्परम् उपायनानि च तदा ददुराज्ञे परस्परम् इति श्रीगणेशपुराणे क्रीडाखण्डे दैत्यदमनं विराट् दर्शनं नामैकषष्टितमोऽध्यायः।